తర్వాత కదా అంటే. ఈ నర్సరీ దగ్గర అరటిపళ్ళు నేను కొనుక్కోయాను. ఫోన్ చేసి ఏ మన తోటలో మాగేస్తే ఎక్కువ మాగిపోయింది, ఇప్పుడు చూస్తే నల్లంగా ఉన్నాయి ఎండకి. రెండు డజన్లు తీస్తాను. నర్సరీ చేయి ఉంటే నర్సరీ దగ్గర బాగుంటాయి, లేకపోతే ఊళ్ళో ఎక్కడైనా తీసుకోవచ్చు. వాళ్ళ దగ్గర ఎందుకు? ఇక్కడ దారం ఇది కరెక్ట్గా ఉంటే చాలు. బటన్ కూడా అందుకనే కట్టేయమన్నా దారం వేసి. పోయినసారి కూడా చెప్పాను వాళ్ళు. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్రయంబకే దేవి నారాయణ నమోస్తుతే. శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతం శతం దీర్ఘమాయుః. ఆగమార్థం చ దేవానాం గమనార్థం చ శుభాం శ్రీకంఠారవం తత్రదేవతాహ్వానం లాంఛనం తమాశాస్తే సుజాతోనశ్యామాశాస్తే ఉత్తరాం దేవయజ్ఞామాశాస్తే హవిష్కరణమాశాస్తే దివ్యం ధామాశాస్తే విశ్వప్రేమాశాస్తే సామగ్రే భాగం దేవేభ్యో రాత్యాయం చంద్రమాశ్రుతిః పుణ్యం భవిష్యలాభం దీర్ఘమాయుః శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతం శతం దీర్ఘమాయుః. ఓం లక్ష్మ్య కేశవాయ స్వహ, నారాయణాయ స్వహ, మాధవాయ స్వహ, గోవిందాయ నమః. ఓం ఆచమ్య కేశవాయ స్వహ, నారాయణాయ స్వహ, మాధవాయ స్వహ, గోవిందాయ నమః. స్వహ నారాయణాయ స్వహ, మాధవాయ స్వహ, గోవిందాయ నమః. చంద్ర ప్రాణాయామి వినియోగ. ఓం భూం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం తస్య ద్రవరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ఆపో జ్యోతిరసో అమృతం బ్రహ్మ భూర్భవేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే తదేవత బ్రాహ్మణ హరిహర సన్నిధౌ అస్మిన్ వర్తమానేన వ్యవహారిక చాంద్రమానేన స్వామదేవత పూజార్థం పూర్వోక్త ఏవం గుణ విశేషణ విశిష్టారస్య యజ్ఞపవన్నామధేయస్య తస్య ధర్మపత్నీ చ అపర్ణ నామ్న్యः తస్య కుమార్యాయాం శివారీ నామధేయస్య సకుటుంబస్య పైడపాలగోత్రోద్భవస్య వెంకటేష్ నామధేయస్య తస్య ధర్మపత్నీ చ శిల్పా నామ్న్యः తస్య కుమార్యాయాం శ్రీరాగ్ నామధేయస్య స కుటుంబస్య క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య రాత్రాదిషు కళ్యాణ పరంపర ద్వారా క్షేమ ఆయుః అఖిలాండ ఐశ్వర్య కీర్తిలాభ ప్రసాద సిద్ధ్యర్థం మమ జాతకరీ జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్ వేదభిः సాధనం శ్రీమహాగణాధిపతయే నమః. శ్రీమహోపానం శ్రీమహాగణాధిపతిదేవతాభ్యో నమః. నానావిధ పరిమళపత్రక్షతాం నమస్కరోమి. గంధాన్ ధారయామి, పుష్పాని పూజయామి. ఓం సుముఖాయ నమః, ఓం ఏకదంతాయ నమః నమః, ఓం అవ్యయాయ నమః, ఓం భూతాయ నమః, ఓం దక్ష నమః, ఓం వాయుప్రదాయ నమః, ఓం కృతినే నమః, ఓం సుప్రదీపాయ నమః, సుఖనిధయే నమః, సురాధ్యక్షాయ నమః, సురారిజ్ఞాయ నమః, మహాగణపతే నమః, మాన్యాయ నమః, మహాకాలాయ నమః, పురుషాయ నమః, पूष्णे नमः पुष्करोक्षिपन्यासाय नमः सर्वकर्ते नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदाय नमः नमः ब्रह्मरूपिण्ये नमः ब्रह्मविद्यादिदानभुवे नमः जिष्णवे नमः विष्णवे नमः विष्णुप्रियाय नमः श्रीमहागणाधिपतिदेवताभ्यो नमः श्रीमहागणाधिपतिदेवताभ्यो नमः नानाविध परिमलपत्र अक्षतान् पुष्पान् साध्यं त्रिवृत्तसंयोहिना ज्योतिं गृहाणमङ्गलं त्रैलोक्यं दिनाभः भक्तान् प्रेक्षामि त्राहिमानरहात् नवो नवो भोगायमानोऽण्डान् केतुषामग्रे वागं देवेभ्यो जदात्यायन् प्रचन्द्रमाश्रितिः। तदेव ताराबलं चन्द्रबलं तदेव विद्या तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तें गृहस्परामि नीति मदं मम अनन्य चिन्त्य चुमकैश्च वदन्तश्च कपिलो गजकर्णिकां लम्बोदर सर्वकालेषु विघ्नस्नसनदायते कलिसी लक्ष्मीनारायणाभ्यो नमः वाणी हिरण्यगर्भाभ्यो नमः सजीपुरन्दराभ्यो नमः अरुन्धतिभिष्टाभ्यो नमः सीतारामाभ्यो नमः उमामहेश्वराभ्यो नमः गृहदेवताभ्यो नमः इष्टदेवताभ्यो नमः सर्वेभ्यो जनेभ्यो 4 నిమిషాలు अस्माकं सहकुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ समस्त अर्थं मम जन्म नक्षत्रे वशात् नाम नक्षत्रे नाम अष्टक वर्गादि जीव रूपादि बलै महालक्ष्मी महासरस्वती महादुर्गा देवताभ्यो नमः राजं सर्वत्र देवताभ्यो नमः नानाविध परिमलपत्रक्षतान् पुष्पान् समर्पयामि नमस्करोमि। उदकं सत्यं नमनिमन्तर्वमध्ये चिन्तये सकललोकधरित्रीं श्यामां नमोस्तुते। विश्वाभूतागतमाकाय सा सत्ये चमुचे स्वहिष्टः विशाली वनस्पति। तदस्य प्रियं पूर्णधायमदयोसानदेगदा ब्रह्मणा उपहारति एकदशमनायस्ते उदधाति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्टकं राज्यं श्रीमहागणाधिपतिदेवताभ्यो नमः प्रातःकालं तात्कालिक आनन्दमे दिराजनन्तरम् आचमनीयं समर्पय। श्रीराम श्रीराम जय श्रीराम जय राजाधिराजाय प्रसन्नसाहिने नमो वयं मैत्रुणाय कृमहे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय ईशानः सर्वविद्यानामीश्वरः सर्वभू समर्पयामि नमस्करोमि। श्रीमहागणाधिपतिदेवताभ्यो नमः परिपूर्णकटाक्षफलसिद्धिरस्तु। वेदाहमेकं पुरुषं महान्तं आदित्यवर्णं तं सत्यं मरीचीनां पदमिच्छन्ति वेदसः देवेभ्यो आदपतिः ज्ञानं विज्ञानं प्रज्ञानं ज्ञानसुजानं सङ्कल्पमानं प्रकल्पमानम् उपक्लुप्तं वृक्षं श्रेयोषायुष्यं उपतं नवान् स्तम्भः नाथपविस्तानवीरपण्णो सोमानः सुखमस्तु। मुन्दीवराक्षमनोशालमन्दिरं सुखं दधानां तत्र भवति शतमिति शतं दीर्घमायुः वरतेनावर्धयन्ति शतमेव तेन शतात्मानं भवति शतमनन्तं भवति। शतमैश्वर्यं भवति। ओम प्रणाय ओम दानाय ओम समानाय ओम ब्रह्मणे नमः नमः राजराजेश्वरदेवताभ्यो नमः कन्निकापरमेश्वरदेवताभ्यो नमः महंकाली गायत्री त्रिपुरसुन्दरदेवताभ्यो नमः ग्रामदेवताभ्यो नमः ओलेरम्मदलदेवताभ्यो नमः सर्वत्र देवताभ्यो नमः प्रातःकाल नारिकेल फलनैवेद्य ताम्बूल नैवेद्यं समर्पयामि। मध्ये मध्ये पानीं समर्पयामि उत्तरापुष्पं समर्पयामि हस्तप्रक्षालनं समर्पयामि आनन्दकर्पूरनीराजनं कृत्वा महालक्ष्मी देवताभ्यो नमः सरस्वती देवताभ्यो नमः प्रातःकाल आनंद कर्पूर नीराजनं समर्पयामि। नीराजना जय श्री राम श्री राम जय श्री राम जय श्री राम। रामासति जानकी देवी की जय, पवन सुत हनुमान की जय, पवन सुत हनुमान की जय, जय श्री राम जय श्री राम जय सीताराम जय सीताराम। गुरोक्तेवं विशेष विशिष्टायां सुरचितु यजमानस्य मनो अभीष्टफलसिद्ध्य प्रसन्नं। तारागणाकेतुर्हुने सप्त्रेष सप्तदादीप्यमान उल्कापादा श्रेष्ठिपाद ज्योतिर्गणानां सन्तसं सुप्रसन्नमस्तु सर्वदेवता परिपूर्ण कटाक्षबलसिद्धिरस्तु। श्यामा शास्ते उत्तरां देवविद्यामा शास्ते भूयो हविष्करणमा शास्ते दिव्यं शास्ते विश्वस्वरोहयामि गजारोहयामि समस्त राजोपचार शक्तोपचार भक्तोपचार पूजां समर्पयामि। श्रीमहागणाधिपदेवताभ्यो नमः रक्तहीनं मन्तहीनं कलिशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्र स्थितो मातृगणाश्रितः कुक्षौ तु सागरसभ्यं समर्पयामि। पादयोर्पाद्यं समर्पयामि स्नपयामि स्नानं समर्पयामि अक्षतां समर्पयामि अक्षतां समर्पयामि गन्धान् धारयामि पुष्पाणि पूजयामि। सुधायै नमः ओं सुधायै नमः ओं धन्यायै नमः हिरण्मयायै नमः ओं लक्ष्मीयै नमः ओं नित्यपुष्टायै नमः ओं विभावत्यै नमः ओं आदित्यै नमः ओं दीप्त्यै नमः ओं दीप्ताय नमः ओं वसुधाय नमः वसुधारण्ये नमः ओं कमलायै नमः ओं कान्तायै नमः ओं कामाक्ष्यै नमः ओं क्रोधसम्भवायै नमः ओं अनुग्रहस्तु। ॐ दक्षं यो रावृणेमहे गातुं विज्ञाय गातुं विज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगादुवेषुजं शन्नो हस्तः त्रिपदेशं चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। सहस्रवीरुषा पुरुषः सहस्राक्षः सहस्रपात् सभोवन्स्यामृतं दिविः द्रवादोद्भुदयत्पुरुषः पादोऽस्यः भवात् पुनः ततो विश्वन्यक्रामत् शासनानसनेऽभेदस्मात् विराडजायतमग्रतः तेन देवाय जन्ता साध्या वशेते तस्मात् यज्ञः सर्वतः समाय विद्यते यज्ञेन यज्ञमयजन्त देवा तान् धर्मान् वर्तमान्यासं देहनागं महिमा तत्र पूर्वे। षण्णो चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपते अम्बिकापते उमापते पशुपते नमो नमः। अभयाञ्जनेय स्वामिदेवताभ्यो नमः। हरिद्रोदकस्नानं समर्पयामि। भवे भवे नातिभवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय मनोन्मनाय नमः। अघोरे जातं जायमानं च यत् सर्वो हेष रुद्र तस्मै रुद्राय नमो। बन्धनात् गन्धद्वारां दुरादृष्टां गरीश्वरीं ईश्वरीं सर्वभूतानां तामिहोपक्वे श्रियं दिगन्धान्धारयामि। ते सहस्रमयितं। सर्वानव यजामहे मृत्यवे नो हनुमत् प्रचोदयात्। ओम नमस्ते अस्तु भगवन् विश्वेश नमः। विश्वे देवा सुवत्समारस्यादुषदा देवी वासिके ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः प्रियाय नमः। ओं दान्ताय नमः। ओं शरणत्राणस्तराय नमः। ओं वालिप्रमदनाय नमः। ओं वङ्गिने नमः। सत्यवाचे नमः। ओं सत्यविक्रमाय नमः। ओं सत्यव्रताय दण्डकारण्यवर्तनाय नमः। ओं हल्याशापशमनाय नमः। ओं पितृभक्ताय नमः। वरप्रदाय नमः। जितेन्द्रियाय नमः। जतक्रोधाय नमः। जतामित्राय नमः। जगद्गुरवे नमः। वृक्षभन्याय नमः। मुनिसंस्तुताय नमः। पदसर्वघनाशिनाय नमः। आदिपुरुषाय नमः। परमपुरुषाय नमः। सेतुकृते नमः। जतवारासिये नमः। सर्वतीर्थमयाय नमः। ओम हरये नमो धनुर्धराय नमः नमो विभीषणपरिष्टात्रे नमो सर्वावग्रमच्युताय नमो परमात्मने नमो परस्मै ब्रह्मणे नमो सच्चिदानन्दाय नमो परस्मै ज्योतिषे नमो परस्मै धाम्ने नमो पराकाशाय नमो परात्पराय नमो परेशाय नमो पाराय नमो सर्वदेवात्मकाय नमो परस्मै अमोघवृद्धये नमः। इष्टदाय नमः। अनिष्टनाशिकाय नमः। अर्धाय नमः। अनर्थापहारिणे नमः। समर्थाय नमः। रामसेवकाय नमः। अर्जुने नमः। धन्याय नमः। असुरारापये नमः। पुनरीकाक्षाय नमः। आत्मभुवे नमः। संकर्षणाय नमः। विशुद्धात्मने नमः। विद्याराशाय नमः। सुरेश्वराय नमः। असुरोद्धारकाय नमः। नित्याय नमः। भृङ्गिने नमः। चण्डिने नमः। गणेशाय नमः। गणसेविताय नमः। कर्माध्यक्षाय नमः। सुग्रीवाय स्तुताय नमः। प्रवङ्गमाय नमः। ओं कुशलाय नमः। सुधानाय नमः। शेषाय नमः। वासुदये नमः। नमः समुद्राय नमः। श्रीप्रदाय नमः। शिवाय नमः। उदिक्रमणाय नमः। देवाय नमः। संसारभयनाशनाय नमः। वाद्यवन्दनकृते नमः। विश्वनेत्रे नमः। विश्वप्रतिष्ठिताय नमः। लङ्कारये नमः। कालपुरुषाय नमः। लङ्किजगाय नमः। कृष्णाय नमः। ब्रह्मचारिणे नमः। जितेन्द्रियाय नमः। मीर्वराय नमः। वीराय नमः। पुण्यगताय नमः। जगत्पावनपावनाय नमः। देवेशाय नमः। जितरो रामाश्री जानकी देवी की जय। भक्त हनुमान की जय। पवन सुत हनुमान की जय। जय श्री राम। जय श्री राम। जय श्री राम। जय श्री राम। जय हनुमान। जय हनुमान। जय हनुमान। जय हनुमान। जय हनुमान। जय हनुमान। रामायणाय नमः। वक्त्रं पूजयामि। प्रसन्नवदनाय नमः। वदनं पूजयामि। पिङ्गलनेत्राय नमः। नेत्रे पूजयामि। श्रुतिपारायणाय नमः। श्रोत्रे पूजयामि। ऊर्ध्वपुण्ड्रपुधारिणे नमः। कपोलं पूजयामि। मणिकण्ठमालिकाय नमः। शिरः पूजयामि। सर्वाभीष्टप्रदायनाय नमः। सर्वाण्यङ्गानि पूजयामि। व्याख्यन्महिषुसुहायत्वा क्रुद्धः परोपुनः अधिवर्त्य सकलमध्ये तत्यग्निश्चोदीपयामसि। शृङ्गे शृङ्गवाच मातामेत्री महतामहे। विराहमेकं पुरुषं महान्तं आदित्यवर्णं तमसः चन्द्रवेदसहायो देवेभ्यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः। नमो ऋचाय ब्राह्मयोरुचं ब्राह्मं जनयन्तः। क्रमे श्वेतोरुगायः प्रदक्षिणस्तैते वीर्येण मृगो न भीमः। शुक्रो दृष्टाः यस्य ऋषिक्रमे सुदक्षिण भुवनानि प्रविष्णवे शूषमे मत्सः। सीतारामचन्द्रस्वामिने भयाञ्जनेय स्वामिने आनन्दकर्पूरनीराजनं समर्पयामि। जय श्रीराम। जय श्रीराम। अयोध्या राम गोविंद गोविंद। दशरथानंद गोविंद गोविंद। कोदंड राम गोविंद गोविंद गोविंद। नमः सर्वमायाविभञ्जनाय नमः। सर्वबन्धविमुक्त्रे नमः। रक्षो विध्वंसकारकाय नमः। परविद्यापरिवाराय नमः। परशौर्यविनाशनाय नमः। परमयन्त्रप्रभेदकाय नमः। सर्वग्रहविनाशिने सर्वदुःखहराय नमः। सर्वलोकचारिणे नमः। मनोजवाय नमः। मानसलोज्ज्वलाय नमः। महाबलपराक्रमाय नमः। कारागृहविमुक्ते नमः। शृङ्खलाबन्धविमोचकाय नमः। नमः शांताय नमः। प्रसन्नात्मने नमः। शतकण्ठमदाय नमः। योगिने नमः। रामकथालोलाय नमः। सीतान्वेषण రెండు బకెట్లు తీసుకున్నా. వాళ్ళు ఊర్లో దేవుడు ఉత్సవం ఉందంటారు ఈరోజు వాళ్ళ అత్తగారు. అభయాంజనేయ స్వామితాభ్యో నమః. సహస్రనామ అష్టోత్తరధాంగ పూజాం సమర్పయామి. నమస్కరోమి. కోదండ రామ గోవింద, కళ్యాణ రామ గోవింద, దశరథ రామ గోవింద, సీతారామ గోవింద, జానకి రామ గోవింద, జానకి రామ గోవింద, అఖిలాండ గౌడ బ్రహ్మాండ నాయక గోవింద, అఖిలాండ గౌడ బ్రహ్మాండ నాయక గోవింద, అఖిలాండ గౌడ బ్రహ్మాండ నాయక గోవింద, గోవింద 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 గోవింద. ధూపోయం ప్రయుక్తాం దుఃఖమాగ్రాపయామి సాధ్యం తులసిసముక్తమహినా జ్యోతిం గృహాణమంగళం త్రైలోక్యం త్రిప్రాపః భక్తాన్ దివింగరిచ్ఛామి త్రాహిమా నరహాద్గోరా దివ్యజ్యోతిరమోషతే. ధూపం దృశ్యాం తతస్య ప్రియం పాదస్యాం నరో యత్ర దేవమదంతి గురుత్తమస్య నైవేంద్రితస్య శ్రీరాం ప్రజ్ఞానం జ్ఞాన సంకల్పమానం. राम लक्ष्मण जानकी, राम लक्ष्मण जानकी, राम लक्ष्मण जानकी, राम लक्ष्मण जानकी, जय बाबा हनुमान की, जय बाबा राम लक्ष्मण जानकी, राम लक्ष्मण जानकी, राम लक्ष्मण जानकी, राम राम लक्ष्मण जानकी, श्री राम, जय श्री राम, जय श्री राम लक्ष्मण जानकी, राम लक्ष्मण जानकी, राम लक्ष्मण जानकी, जय बोलो, जय बोलो हनुमान की, जय श्री राम, जय श्री राम, जय बोलो हनुमान की, राम लक्ष्मण जानकी, जय श्री राम, जय श्री राम। अभयांजनेय स्वामिने प्रातःकालानंद कर्पूर नीराजनं समर्पयामि। नीराजनानन्तरम् आचमनीयं समर्पयामि। नमस्करोमि। जय श्री राम, जय श्री राम, जय श्री राम, जय सीताराम, जय सीताराम, जय सीताराम। वीराय वैष्णवाय महाराजाय नमः। ज्ञानसरन्त्यानामीश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्माशिवोम्य सदाशिवोम्। दशरथतनया विद्महे सीतावल्लभाय धीमहि तन्नो श्रीरामचन्द्र प्रचोदयात्। जनकस्य మంత్రహీనం క్రియాహీనం భక్తిహీనం ఏదన్నా పొరపాటు సీతారామచంద్ర స్వామితాభ్యో నమః। భయాంజనేయ స్వామితాభ్యో నమః। సర్వత్ర దేవతాభ్యో నమః। దివ్య సువర్ణ మంత్రపుష్పం సమర్పయామి। దూరం ఇదైపోయింది అభిషేకం చేస్తారు అభిషేకం అయిన తర్వాత. జై జై శ్రీరామ్, జై శ్రీరామ్, జై జై శ్రీరామ్, జై హనుమాన్, జై హనుమాన్, జై హనుమాన్, జై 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 జై హనుమాన్. రామ లక్ష్మణ జానకి జై బోలా समरक्षकराहु को डरना आपन तेज संहारो आपै तीनों लोक आकते कांपै भूत पिशाच निकट नहीं आवै महावीर जब नाम सुनावै नासै रोग हरै सब पीरा जपत निरंतर हनुमत वीरा संकट ते हनुमान छुड़ावै मन क्रम वचन ध्यान जो आवै सब पर राम तपस्वी राजा तिनके काज सकल तुम साजा और मनोरथ जो कोई लावै सोई अमत जीवन राम रसायन तुम्हारे पास। ఎంతెంత పెంచుకున్నారో ఫోటోలు ఎక్కువ పెడుతున్నారు. అమ్మో నాకు అన్నం పెట్టమ్మ. सहित अहिष चम कुबेर दिगपाल कहते कवि कोविद कहि सके कहते तुम उपकार सुग्रीव कीन्हा राम मिलाय राजपद दीन्हा तुम्हर मंत्र विभीषण माना लंकेश्वर भव सब जग जाना जग सहस्र जोजन पर भानु लील्योताहि मधुर फल जानु प्रभु मुद्रिका मेलि मुख माहि जलधि लांघि गई अचरण जाहि दुर्गम काजा जगति की जयते सुगम अनुग्रह तुम्हर देते। ब्रह्मवत्सः श्रोत्रं दक्षिणः देवी हिरण्यगर्भिणी देवी प्रचोदरी सत्यायनी शिवा मित्रवडीशाय शृङ्गे शृङ्गे यज्ञे यज्ञे शृङ्गविष्णुवारणीकरशिव शिवाय देवी मान्यक्षरवल्लभां धनुर्धराय विद्महे सर्वसिद्धैर्यः शृण्वन्ति श्रोणामृतस्य रूपां कन्यामस्यापशृणोयाजान् आरामेदिनहरामहे मधुज्ञां प्रीचीने नासंहविषा यजामहे त्रेधा विष्णुर्दायोतक्रमे महेन्द्रवीं पृथिवीं परीक्षं स्वच्छ्रोणे दृशुस्नानापुण्यग्ं श्लोकं यजमानाय रण्वते सोना पृथिवी भवानि अन्तरिक्षानिवेशिनी यस्यानसंवत्प्रदाः आदिद्रवेवा गन्धर्वास्यापितरसुरास्ते साधुं सर्वभूतानां सावित्री गायत्री ఇంకో బకెట్ తీసుకోనా స్టీల్ బకెట్ తీసుకో వర్ణరత్నమణిమండపमध्ये చింతయస్తకలోధరిత్రీం శ్యామాం చిత్రాన్నరత్నభూషితాం చతుర్భుజాం కనకపయోధాన్యతాం జై శ్రీరామ్. ఎలక్షన్ కోడ్ కాగానే వాడు హరిత్ గారికి తీసుకెళ్ళాలి. ఎక్స్ గారికి నాథాయ ధీమహి తన్నో లక్ష్మణ ప్రచోదయాత్. రామానుజాయ విద్మహే మాండవీనాథాయ ధీమహి తన్నో భరత ప్రచోదయాత్. రామానుజాయ విద్మహే కీర్తినాథాయ ధీమహి తన్నో శత్రుఘ్న ప్రచోదయాత్. నమః శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. గ్రామ దేవతాభ్యో నమః. సర్వత్ర దేవతాభ్యో నమః. ప్రాతఃకాల దివ్య సువర్ణ మంత్రపుష్పం సమర్పయామి. నమస్కరోమి. సీతాపతి రామచంద్రకి, సీతాపతి రామచంద్రకి. జన్మాంతరకృతాని జాతాని తాని వినశ్యంతి ప్రదక్షిణం పదే పదే. పాపోహం పాపకర్మాణాం పాపాత్మా పాపసంభవాం త్రాహి మాం కృపయా ధీర శరణాగతవత్సల. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష జనార్దనః. సీతారామచంద్ర స్వామి దేవతాభ్యో నమః. అభయాంజనేయ స్వామి దేవతాభ్యో నమః. ఆత్మ ప్రదక్షిణ నమస్కారం సమర్పయామి. నమస్కరోమి. రామవరారణి శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరారణి. ఆపదాముపహర్తారాం ధాతారాం సర్వసంపదా లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. ఆపదాముపహర్తారాం ధాత సీతారామచంద్ర ప్రభుకే అఖిలాండ కోటి పూజలకు కూడా వేస్తారా శాలువలు? చెప్పారు కదా మీరు ఎక్కడ దూకమంటే అక్కడ దూకుతానన్న ఆత్మీయ సమావేశానికి వచ్చి ఏం చేద్దాం. ఆం నిరంజవాత్రం మధా పూర్ణధారిమదో యోసాని వేగతా బ్రహ్మణా ఉపహారదే ఏకదశమనాయిస్తేజధాతి సామ్రాజ్యం భోజ్యం స్వరాజ్యం వైరాజ్యం పారమేష్టికం రాజ్యం మహారాజ్యమాధిపతి సమంతపర్యా. సీతారామచంద్ర స్వామి దేవతాభ్యో నమః. అభయాంజనేయ స్వామి దేవతాభ్యో నమః. గ్రామ దేవతాభ్యో నమః. సర్వత్ర దేవతాభ్యో నమః. ఆనంద కర్పూర నీరాజనం సమర్పయామి. నీరాజనానంతరం ఆచమనీయం సమర్పయామి. నమస్కరోమి. ధాతా పురస్తాద్యముదాజిహారా శంకరపర్విద్వా దేవా అగ్రే తత్ప్రవన్న అస్మైవం బ్రాహ్మణ విద్యాత్ తస్య దేవా అస్మతే గ్రేష్మే అహోరాత్రే వా స్వాం నక్షత్రానురూపం అశ్వినం వ్యాప్తం ఇష్టం మనిషానాం మనిషానాం సర్వం మనిషానాం. ఓం దశ్యం యో రావణీమహే గాతుం విజ్ఞాయ గాతుం విజ్ఞపతే దైవే స్వస్తిరస్తునః స్వస్తిరమానుషభ్యా ఊర్ధ్వం జిగాతిపేషజం షన్నా అస్తహద్విపదేశం చతుష్పదే రాజాధిరాజాయ ప్రసహ్యసాహినే నమో వయం వైశ్రుణాయ కృమహే సమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో ఈశాన సర విద్యానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదాశివోం దశరథతనయాయ విద్మహే.